यति कृतनियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। काव्यप्रकाशे अर्थालंकार विचारस्य प्रकरणं वर्तते। तत्र स्वभावोक्ति अलंकारः प्रतिपादितः। अद्य द्वौ अलंकारौ विवेचनीयौ स्तः। व्याजस्तुतिः सहोक्तिश्च। तत्र व्याजस्तुतिः इति यत् अस्य अलंकारस्य नाम वर्तते, तत्रैव बीजरूपेण व्याजस्तुतेः लक्षणं सन्निहितं विद्यते। व्याजस्तुतिः अत्र द्विधा समास विग्रहः। व्याजेन स्तुतिः व्याजस्तुतिः। व्याजेन केनचित् मिशेन या स्तुतिः भवति सा व्याजस्तुतिः। एवं व्याजः एव स्तुतिः, व्याज रूपा स्तुतिः व्याजस्तुतिः। एवं द्विधा विग्रहः अत्र भवति। तत्र व्याज रूपा स्तुतिः व्याजस्तुतिः, व्याजेन वा स्तुतिः व्याजस्तुतिः इति निर्वचनं वर्तते। अत्र किं भवति, निंदा वाच्या भवति। तो वाच्यया निंदया कस्यचित् स्तुतिः प्रतीयते, प्रशंसा प्रतीयते। तत्र स्तुतिः व्याज रूपा भवति। तत्र निंदा या भवति सा व्याज रूपा भवति। वस्तुतः निंदा तत्र तात्पर्य विषयः न भवति। तात्पर्य विषयः तत्र स्तुतिः एव भवति। अतः तत्र स्तुतिः व्याज रूपा भवति, निंदा रूपा भवति, किंतु पर्यवसाने तत्र स्तुतिः प्रतीयते। एषा व्याजस्तुतिः द्विधा भवति। वाच्यया निंदया व्यंग्यायाः स्तुतेः प्रतीतिः भवति इति एकः प्रकारः। वाच्या भवति स्तुतिः, किंतु वाच्यायाः स्तुतेः व्यंग्या भवति निंदा। तदेव उच्यते मुखे निंदा। प्रारंभे जा निंदा वर्तते, प्रारंभे या स्तुतिः वर्तते, तो निंदा स्तुतिः वा यदा अन्यथा रूढ़ी भवति
अन्यथा पर्यवसानं भवति यत्र निंदा अन्यथा स्तुति रूपेण पर्यवसन्ना भवति अथवा स्तुति यत्र निंदा रूपेण पर्यवसन्ना भवति तत्र व्याज स्तुति अलंकारः। तो मुखे प्रारंभे प्रतीयमाना निंदा, प्रारंभे वाच्यभूता निंदा या व्यंग्य पर्यवसन्ना भवति, व्यंग्ये पर्यवसिता भवति, सा प्रथमा व्याजस्तुति। अर्थात स्तुतौ पर्यवसन्ना वाच्या निंदा प्रथमा व्याजस्तुति। एवं निंदायां पर्यवसन्ना वाच्या स्तुति द्वितीया व्याजस्तुति वर्तते। तो मुखे प्रारंभे अभिधीयमाना अभिधया बोध्यमाना अन्यथा पर्यवसन्ना निंदा अन्यथा पर्यवसन्ना स्तुति वा व्याजस्तुति अस्ति। उदाहरणं दीयते व्याज रूपा व्याजेन वा स्तुतिः इति विग्रह वृत्तौ कृतं विग्रह वृत्तौ कृतः। तब व्याज रूपा या स्तुति भवति असत्य भूता यत्र स्तुति भवति तब व्याज रूपा स्तुति व्याजेन वा स्तुति इति अत्र विग्रहः उक्तः। तत्र क्रमेण उदाहरणं दीयते। यथा कस्यचन राज्ञः वर्णनम् अस्ति हित्वा त्वामुपरोध बन्ध्य मनसां मन्येन मौलिः परः लज्जावर्जनमन्तरेण न रमाम् अन्यत्र सन्दृश्यते यस्त्यागं तनुतेतरां मुखसतैः इत्याश्रितायाः श्रियः प्राप्य त्यागकृतावमाननमपि त्वय्येव यस्याः स्थितिः। अत्र अभिधया वृत्त्या प्रतिपाद्यते यत् हे राजन् त्वम् आश्रितानां पालने न सावधानः। ये त्वाम् आश्रिताः सन्ति तेषां पालनं त्वं न करोषि। यतः या लक्ष्मीः वर्तते सा त्वाम् आश्रिता किन्तु त्वया तस्याः लक्ष्म्याः परित्यागः क्रियते। लक्ष्मी रूपा नायिका लक्ष्मी रूपा देवी त्वाम् आश्रिता किन्तु सा आश्रिता लक्ष्मी त्वया त्यज्यते। यदा लक्ष्मी त्यज्यते तदा त्यक्तायपि लक्ष्मी पुनः पुनः त्वामेव आश्रयति। किंतु
भवान् पुनः पुनः तस्याः त्यागं करोति। अतः आश्रित त्यागे, आश्रिता पालने शिरोमणिः त्वम्, आश्रितानां परित्यागे यावन्तः कृतसंकल्पाः सन्ति तेषु त्वं मौलिः श्रेष्ठः वर्तसे। आश्रित त्याग शिरोमणिः त्वम् असि। किंच लक्ष्मीः या वर्तते सा निर्लज्जा अस्ति। सा त्वया त्यागेन अपमानिता सती अपि पुनः पुनः त्वामेव आश्रयति। अतः लक्ष्मी सदृशी काचनापि अन्या निर्लज्जा नास्ति, मनस्विता रहिता नास्ति। एषा निर्लज्जा लक्ष्मीः त्वया परित्यक्तापि त्वामेव भूयो भूयः आश्रयति। इति अस्य श्लोकस्य तात्पर्यं वर्तते। कविः कथयति, अहं मन्ये, अहं संभावयामि यत् त्वां हित्वा, त्वां राजानं त्यक्त्वा उपरोधबन्ध्य मनसाम्, उपरोधः आश्रितान् प्रति यः अनुरोधः वर्तते, आश्रितानां यः स्वीकारः वर्तते, उपरोधः तेन बन्ध्यं वर्तते, रहितं वर्तते मनः हृदयं येषां, तेषाम् उपरोधबन्ध्य मनसां मौलिः श्रेष्ठः शिरोमणिः त्वां विहाय परः कश्चित् नास्ति। अर्थात त्वमेव आश्रित त्याग शिरोमणिः, उपरोधबन्ध्य मनसां मौलिः, त्वां हित्वा कश्चन अपरः नास्ति। एवमेव लज्जा वर्जनम यत् वर्तते, निर्लज्जता या वर्तते लज्जायाः वर्जनम, लज्जायाः यः त्यागः, तत् लज्जा वर्जनम रमाम अंतरेण लक्ष्मीं विना अन्यत्र न संदृश्यते। अर्थात लक्ष्मी ही एव लज्जा त्यागे शिरोमणिः, लक्ष्म्या भिन्ना काचिदपि निर्लज्जा नास्ति। निर्लज्जतमा एषा लक्ष्मी वर्तते। तर्रमाम् अंतरेण लक्ष्मीं विना लज्जावर्जनम, लज्जायाः परित्यागः अन्यत्र अन्यस्यां यस्यां कस्यांचिदपि
संदृश्यते नानुभूयते। लक्ष्मी निर्लज्जतमा कस्मात् कारणात् त्वम् आश्रितत्याग शिरोमणिः कस्मात् कारणाच्च लक्ष्मी निर्लज्जतमा। तत्र उत्तरार्धेन प्रतिपाद्यते कि यह भवान अथवा यह भवान श्रियः त्यागम तनुते तराम। श्रियः लक्ष्म्याः यह भवान त्यागम अतिशयेन तनुते अर्थात अतिशयेन त्यागम करोति। या कथम त्यागम करोति तो मुखशतैः। मुख शब्दः अत्र उपायपरः। तो मुखानां शतैः उपायानां शतैः त्वं त्यागम करोषि। अथवा या लक्ष्मी आश्रिता वर्तते। कीदृश्याः लक्ष्म्याः तो आश्रितायाः। एषा लक्ष्मी त्वाम आश्रिता। कथम एषा आश्रिता तो युद्धादि रूपाः ये अनेके उपायाः सन्ति यानी मुखानि सन्ति तैः तैः उपायैः समागत्य त्वाम आश्रितायाः श्रियः भवान् निरन्तरं त्यागं तनुते। किंच यस्याः श्रियः यस्याः लक्ष्म्याः त्वयि एव स्थितिः वर्तते। परित्यक्तापि लक्ष्मीः त्वामेव आश्रयति। अन्या काचन परित्यक्ता यदि भूयो भूयः भवति तर्हि कदाचिदपि तं पुरुषं नाश्रयति। अतः त्यागकृतावमाननम् त्यागेन कृतं यत् वर्तते अवमाननम् अपमानः तत् अवमाननम् अपमानं प्राप्य अपि यस्याः लक्ष्म्याः त्वयि एव स्थितिः भवति। त्वयि एव स्थानं त्वयि एव मर्यादा भवति। भूयो भूयः परित्यक्तापि लक्ष्मीः त्वामेव आश्रयति। अतः लक्ष्मी भिन्ना काचिदपि निर्लज्जा नास्ति। एवं पुनः पुनः उपायशतैः आश्रिता त्वां प्राप्ता या श्रीः वर्तते तस्याः आश्रितायाः अबलायाः स्त्रियाः श्रियः भूयो भूयः त्वया त्यागः क्रियते। तो आश्रित त्यागे भवान् शिरोमणिः। एवं च निर्लज्जासु शिरोमणिः वर्तते श्रेष्ठा वर्तते लक्ष्मीः इति वाच्यार्थः। अत्र अयं वाच्यार्थः शब्देन अभिधया बुद्ध्यः अर्थः निंदारूपः वर्तते कि यह आश्रितायाः त्यागं करोति
त्यक्ता या वर्तते सा पुनः पुनः तमेव आश्रयति, अतः यत्र त्यक्तायाः अपि निंदा एवं च आश्रितायाः त्यक्तुः अपि निंदा प्रतीयते। एवं वाच्या वर्तते यत्र निंदा। अत्र कवेः विवक्षा राज्ञः स्तुतौ वर्तते। निंदा द्वारा अयं कविः राज्ञः स्तुतिं करोति। आश्रित त्याग रूपा या निंदा वर्तते, अनेन प्रति व्यज्यते यत् त्वं महादाता त्वं वदान्यः दातृषु श्रेष्ठः, कि लक्ष्मी पुनः पुनः त्वत्पुण्य प्रभावात् आगच्छति, यावत् दीयते तावत् लक्ष्मी वर्धते एव, त्वयि लक्ष्मी अनुरक्ता भवति इति स्तुतौ कवेः तात्पर्यं वर्तते। एवं अत्र वाच्या निंदा स्तुतौ पर्यवसन्ना। तस्तुतौ पर्यवसन्ना वाच्या निंदा। अत्र वस्तुतः निंदा व्याज रूपा स्तुति वर्तते। निंदा या वर्तते सा वास्तवी नास्ति, सा व्याज रूपा वर्तते। अतः व्याज स्तुति अलंकारः अत्र अस्ति। एवं स्तुति पर्यवसायिनीं निंदाम उदाहृत्य अग्रे निंदा पर्यवसायिनीं स्तुतिम उदाहरति। हे हेलाजित बोधिसत्व वचसाम किं विस्तरैः तोयधे, नास्ति त्वत्सदृशः परः परहिता धाने गृहीतव्रतः। त्रिष्यत्पान्थ जनोपकारक घटना वैमुख्य लब्धा यशो भार प्रोद्वहने, करोसि कृपया साहायकम यन्मरोः। अत्र कविः समुद्रस्य स्तुतिं करोति। वाच्य रूपा यत्र वर्तते स्तुतिः। हे तोयधे, तोयानि जलानि धीयन्ते यस्मिन् स तोयधिः। हे जलधे, हे समुद्र, त्वत्सदृशः त्वया तुल्यः परः जनः परः पदार्थः अन्यः पदार्थः परहिताधाने परोपकार करणे परस्य हितस्य करणे गृहीतव्रतः नास्ति। गृहीतं व्रतं येन स गृहीतव्रतः नास्ति। हे समुद्र, त्वमेव परहितकारीषु परहितैषिषु श्रेष्ठः शिरोमणिः। त्वत्सदृशः कश्चित् हितकारी अस्मिन् संसारे नास्ति। विस्तरैः किं
विस्तरेण किम अहम प्रतिपादयामि समासेन एतत् त्वया श्रोतव्यम् एतत् त्वया ज्ञातव्यम्। हे समुद्र, त्वत्सदृशः कश्चिदपि अन्यः परोपकारी नास्ति। त्वमेव परोपकारिषु मूर्धन्यतमः श्रेष्ठ। किंच हेतो यदहे त्वं कीदृशः हेलाजित बोधिसत्व। बोधिसत्व शब्देन बुद्धाः गृह्यन्ते। बुद्धत्व प्राप्तये ये प्राणिनः यतमानाः सन्ति ते बोधिसत्त्वाः उच्यन्ते। ते बोधिसत्त्वाः निरंतर सदयाः परोपकार करण दक्षाः परहिताय स्वशरीरेपि निस्पृहाः ते भवन्ति स्वशरीरम् अपि उपेक्षन्ते। तो बुद्धत्व प्राप्तये यतमानाः ये सन्ति भावी बुद्धत्वम् आदाय बोधिसत्त्वाः अपि बुद्ध शब्देन व्यपदिश्यन्ते। अतः कोशेषु बुद्ध पर्यायत्वेन बोधिसत्व शब्दः अपि पठितः अस्ति। बुद्धस्तु श्रीघनः शास्ता बोधिसत्वो विनायकः। तो हेलया लीलया अनायासेन प्रयत्नं विनापि जिताः सन्ति पराभूताः सन्ति बोधिसत्त्वाः बुद्धाः परमकरुणावन्तः बुद्धाः येन तादृशः त्वं हे तोयधे हे समुद्र त्वं परहितकरणे बोधिसत्त्वानपि बुद्धानपि जितवान्। अर्थात बुद्धेभ्यः अपि त्वम् अतीव करुणावान् परहितकारी च। त्वत्तः अधिकाः बौद्धाः न सन्ति परोपकार करणे बुद्धाः अपि त्वत्तः न्यूनाः सन्ति। त एतादृशः हे हेलाजित बोधिसत्व वचसां मम वचनानां विस्तरैः किं प्रयोजनम् एतावदेव ज्ञायताम् यत् त्वत्सदृशः अन्यः कश्चित् परहिताधाने गृहीतव्रतः नास्ति। कथं त्वं सहायतां करोषि कस्य तम मरोः मरुस्थली या वर्तते तस्याः मरुप्रदेशस्य मरोः यत् साहाय्यकं करोषि। मरोः मरुस्थलस्य साहाय्यकं सहायतां त्वं करोषि। योपधात् गुरुपोत्तमात् ऊञ् इति सूत्रेण अत्र सहाय शब्दात् भावे ऊञ् प्रत्ययः वर्तते। अतः सहायस्य भावः साहाय्यकम् अर्थात सहायतां। त्वं कृपया करोषि करुणया करोषि मरुस्थलस्य
मरुस्थलस्य कस्मिन् कर्मणि त्वं सहायतां करोषि तो उच्यते अयसो भार प्रोद्वहने। मरुप्रदेशस्य अयसः अस्ति, अकीर्तिः अस्ति। तस्मात् मरुप्रदेशे ये पिपासिताः जनाः आगच्छन्ति ते तत्र जलं न लभन्ते। अतः ते तत्र जलाभावेन म्रियन्ते। मरुस्थलं स्वान्तस्थं जलं तस्मै न प्रयच्छति। अतः तस्य अयसः महत् वर्तते। तो अयसो रूपः जः भारः वर्तते, अयससः यः भारः वर्तते तेन अयसो भारेण आक्रान्तः अस्ति स मरुप्रदेशः। तो तस्य अयसो भारस्य धारणे त्वं मरोः सहायतां करोषि। यथा कश्चित् भारवाही अतिभारं शिरसि निधाय आगच्छति तर्हि कश्चन कारुणिकः कथयति, अरे महता भारेण त्वं खिन्नः, देहि इमं भारं कञ्चित् कालं यावत् स्वशिरसि अहं धारयामि अथवा गन्तव्यं त्वां प्रापयामि। तो यथा कारुणिकः कश्चन अन्यस्य भाराक्रान्तस्य गुरुतमं भारं स्वशिरसि निधाय तम उपकरोति, तथैव त्वम अपि करुणया मरोः अयसो भार प्रोद्वहने। अयससः यः भारः वर्तते, महान् भारः, तस्य प्रकर्षेण उद्वहने धारणे सहायकं करोषि। एतादृशः महान् अयसो भारः लब्धः मरुस्थलेन प्राप्तः। कथं कि तृष्यन्तः ये सन्ति पान्थाः नित्यं ये पथि चरन्ति, पथो न नित्यं। तो पान्थाः ये नित्यं पथि चलन्ति तेषां तृष्यतां तृष्णाकुलानां पिपासतां पान्थानां जनानां यह उपकारः वर्तते, जलदान रूपः यह उपकारः वर्तते, तस्य उपकारस्य या वर्तते घटना संबंधः, तस्य संबंधस्य तस्मात् संबंधात् अर्थात तृष्यत पान्थजनोपकार घटनायाः वैमुख्येन विमुखतया लब्धम यत् वर्तते अयशः, अर्थात लब्धानि यानि सन्ति अयशांसि महत्यः अकीर्तयः, तेषाम् अयशां भारस्य प्रोद्वहने त्वं मरोः सहायतां करोषि। मरुस्थलं मरुप्रदेशः महद अयसः अर्जयति, यतो हि स पिपासतां पान्थजनानाम् उपकारकरणात् विमुखः अस्ति। तेन वैमुख्येन तस्य अयशः भवति कि मरुस्थलम् अयशस्वी वर्तते, मरुप्रदेशः अयशस्वी वर्तते, यतो हि
तत्र तृष्यन्तः पान्थाः जलं न लभन्ते। ते एतादृशस्य मरुप्रदेशस्य त्वं सहायतां करोषि। तो समुद्रः यः वर्तते सोऽपि मरुस्थलस्य सहायतां करोति। तृष्यन्तः पान्थजनाः यदा उपसमुद्रं यान्ति तदा समुद्रजलस्य क्षारत्वेन अपेयजलः स वर्तते समुद्रः। तो तृष्यतां पान्थानाम् उपकारकरणात् यत् वैमुख्यं तेन लब्धम् अयसः समुद्रेऽपि वर्तते एवं मरुस्थलेऽपि वर्तते। तो त्वं समुद्रः अतीव उपकारी, यतो हि मरुस्थलस्य अयसो भारं त्वं बिभर्षि। तद्भार न्यूनीकरणे कृतसंकल्पोऽसि त्वम् इति अस्य पद्यस्य वाच्यार्थः वर्तते। अत्र समुद्रस्य स्तुतिः क्रियते, अर्थात त्वं परोपकारीषु श्रेष्ठः, मरुस्थलस्यापि निर्जलप्रदेशस्यापि त्वं सहायतां करोषि। अतः समुद्रस्य स्तुतिः अत्र वाच्या वर्तते, किन्तु व्यङ्ग्यरूपेण यत्र समुद्रस्य निंदा प्रति भाति। कवि तात्पर्य विषयः वर्तते समुद्रस्य निंदा, अर्थात मरु प्रदेशवत् समुद्रोपि न पिपासां हरति इति निंदायाम् अत्र पर्यवसानं भवति। एवमत्र वाच्या समुद्र निंदा वाच्या समुद्र स्तुति समुद्र निंदा पर्यवसायिनी वर्तते। अतः द्वितीया व्याज स्तुति अस्ति। अत्र कश्चन शंकितुं शक्नोति, शंकां कर्तुं शक्नोति यत् अत्र अप्रस्तुत प्रशंसालंकारः कथं न स्वीकरणीयः। कि कश्चन तादृशः धनिकः वर्तते यः धनतृष्णया आगतानां दरिद्राणाम् उपकारं न करोति। अयं कश्चन प्रस्तुतः कृपणतमः धनिकः अत्र प्रतीयते, अतः अप्रस्तुत प्रशंसास्तु। तत्र उत्तरं भवति अप्रस्तुत प्रशंसापि भवतु नाम, किन्तु अप्रस्तुत प्रशंसायाः विषयः अन्यः वर्तते। तत्र वाच्या जा वर्तते, वाच्यः ज भवति अप्रस्तुतः अर्थः, तेन प्रस्तुतस्य व्यङ्ग्यता भवति। तत्र वाच्य व्यङ्ग्ययोः कार्यकारण भावः, सामान्य विशेष भावः एवं च सादृश्यम् इत्यादि भवति। किन्तु अत्र व्याजस्तुतेः शरीरं निंदा
स्तुति ही वा वर्तते। स्तुति पर्यवसायिनी निंदा, निंदा पर्यवसायिनी स्तुति ही, तर्हि अत्र विषयः भिन्नः भवति। एवं व्याजस्तुतिः अलङ्कारः यत्र विचारितः। द्विविधा व्याजस्तुतिः। व्यंग्यस्तुति पर्यवसायिनी वाच्या निंदा, व्यंग्य निंदा पर्यवसायिनी वाच्या स्तुतिश्च इति अस्य अलङ्कारस्य द्वैविध्यं भवति। अग्रिमः अलङ्कारः वर्तते सहोक्तिः। तो सहार्थस्य उक्तिः सहोक्तिः वर्तते। सहोक्तिः वस्तुतः द्वयोः पदार्थयोः सम्बन्धः अस्ति। तयोः द्वयोः पदार्थयोः मध्ये एकः पदार्थः गुणः भवति, अर्थात् अप्रधानं भवति, अपरः पदार्थः प्रधानं भवति। तो गुण प्रधान भावेन विशिष्टयोः पदार्थयोः यः संबंधः वर्तते, गुण प्रधान भावावच्छिन्नः यः सह पदार्थः संबंधः, सहार्थ संबंधः सहोक्तिः उच्यते। सहयुक्ते अप्रधाने इति सूत्रेण तृतीया यत्र भवति तत्र यस्मात् तृतीया भवति तदर्थः गुणः भवति, अप्रधानं भवति। किंतु यत्र प्रथमा भवति तत्र प्रथमार्थस्य प्राधान्यं भवति। तो द्वयोः पदार्थयोः यः सहार्थः साहित्यं वर्तते तत् साहित्यम् एव सहोक्तिः अस्ति। अत्र काव्यप्रकाशकारः लक्षयति सा सहोक्तिः वर्तते तो सहार्थस्य बलात् एकं द्विवाचकम्, एकं पदं यत्र सहार्थस्य, सहार्थः साहित्यं यत् वर्तते, सहभावः यः वर्तते, तस्य बलात् तस्य सामर्थ्यात् एकमपि पदं यत्र द्वयोः वाचकं भवति, द्वयोः बोधकं भवति इत्यर्थः। अत्र वाचक शब्दस्य अर्थः बोधकं वर्तते। तो सा सहोक्ति सहार्थस्य बलादेकं द्विवाचकम्। तो एकार्थाभिधायकम् अपि एकस्य अर्थस्य अभिधायकं वाचकम् अपि पदं सहार्थ बलात् यत् उभयस्य द्वयोः अवगमकं भवति सा सहोक्तिः। तर्हि एकार्थ वाचक शब्दनिष्ठम
सहार्थ बल प्रयोज्यम उभयार्थ बोधकत्वम यत वर्तते तत् उभयार्थ बोधकत्वम सहोक्ति ही अस्ति इति काव्य प्रकाशकारस्य तात्पर्यं प्रतीयते। अत्र एवं भवति यत् पुत्रेण सह पिता आगच्छति। तो पुत्रेण सह पिता आगच्छति, अत्र आगमन क्रियायाः पित्राशः प्रथमान्तेन पित्राशः अन्वयः अस्ति, कर्तृत्वेन अन्वयः। तो पितृ कर्तृकम् आगमनम्। तो प्रथमांत पदार्थे गमन कर्तृत्वं वर्तते, किंतु पुत्रेण इति तृतीयान्तः यः पदार्थः वर्तते पुत्रः, तत्र गच्छति इति पदेन बोध्या या वर्तते गमनक्रिया, तस्याः शाब्दः अन्वयः नास्ति, अपितु अर्थः प्रतीयते। पुत्रेण सह पिता आगच्छति, तो सहार्थस्य बलात् सहार्थकं यत् पदं वर्तते साकं समं सह सार्धं, तस्य बलात् गच्छति इति एकस्मिन् प्रथमान्त पदार्थे अन्वयस्य बोधकम् अपि पदं सहार्थ बलात् गच्छति इति पदं स्वार्थान्वयम् तृतीयान्त बोध्ये पदार्थे पुत्रेपि बोधयति। तो गच्छति इति एकार्थ बोधकम् अर्थात एकार्थेन्वय बोधकं गच्छति इति पदं सहार्थस्य बलात् तृतीयान्त पदार्थेपि स्वार्थान्वयं बोधयति। तो शब्दस्य शक्त्या गच्छति इति शब्दः स्वशक्त्या स्वार्थान्वयं शब्द शक्त्या बोधयति। एवं एकान्वय्यर्थाभिधायकम् अपि एकेन पितृरूपेण पदार्थेन अन्वयी यः वर्तते अर्थः गमन क्रियारूपः अर्थः, तो एकान्वयी यः अर्थः वर्तते तस्य अभिधायकम् अपि पदम् अर्थात गच्छति इति पदम् सहार्थस्य बलात् अर्थात सह शब्दार्थस्य अन्वय बलात् यत् उभयस्य उभयान्वय्यर्थस्य अवगमकं भवति बोधकं भवति। एकान्वयिनः अर्थस्य बोधकम् अपि पदं सहार्थस्य बलेन उभयार्थान्वयिनः अर्थस्य बोधकं भवति। तृतीयायाः अर्थः साहित्यं, तर्हि क्रियादि पदार्थस्य तृतीयान्त बोध्ये यह आर्थान्वयः वर्तते, तो आर्थान्वय योग्यत्वं वर्तते तृतीयान्तार्थ पदार्थे, तदेव अप्रधानत्वं वर्तते।
अर्थात आर्थः तत्र अन्वयः भवति, प्रथमान्ते शाब्दः अन्वयः भवति। तो शाब्दत्वं यत्र प्राधान्यं वर्तते पितुः आर्थान्वयत्वं वर्तते, आर्थान्वयित्वं वर्तते तृतीयान्त बोध्ये पदार्थे। अतः तस्य गुणत्वम् अस्ति, अप्रधानत्वं वर्तते। तर्हि तृतीयान्त पदार्थः यः वर्तते सः उपमानं भवति। प्रथमान्त पदार्थः उपमेयः भवति। पुत्र प्रतियोगिक साहित्यवान यः पिता वर्तते, तो पुत्रे पितरि च अत्र समानः धर्मः वर्तते। गमनकर्तृत्वं, गमनरूपैक क्रियाश्रयत्वं समानः धर्मः तत्र भवति। इदम् अस्य लक्षणस्य तात्पर्यं वर्तते। अत्र पुनः शंका भवति, किं पुत्रेण सह पिता गच्छति, अत्रापि सहार्थबलात् गच्छति इति पदं गमनक्रियायाः अन्वयम् उभयस्मिन् बोधयति। पुत्रे पितरि च, तर्हि किम् अत्रापि सहोक्तिः अलङ्कारः, तर्हि उच्यते नहीं। सहोक्तिस्तु अस्ति, सहार्थस्य वचनं तु वर्तते अत्र, किन्तु चमत्कारः तत्र अभिप्रेतः। कवि प्रतिभा विषयत्वं तत्र अभिप्रेतं भवति। अतः गुणभूतः यः पदार्थः, प्रधानभूतः यः पदार्थः, तयोः मध्ये अतिशयोक्तिः प्राणरूपेण यत्र तिष्ठति सा अतिशयोक्तिः कार्यकारणयोः पौर्वापर्ये विपर्यय रूपा भवति क्वचित्, क्वचित् च सा सहोक्तिः या भवति। तत्र श्लेषभित्तिकः श्लेषमूलकः द्वयोः पदार्थयोः अभेदाध्यवसायः भवति। अत्र बहुविचारणीयं भवति, किन्तु काव्यप्रकाशः यत्र आश्रीयते तर्हि एवं जातं सहार्थबलात् एकस्यापि पदस्य उभयान्वय्यर्थबोधकत्वं सहोक्तिः अस्ति। सहार्थक शब्दस्य उक्ति भवति, यतः सहोक्ति इति नाम वर्तते। तत्र उदाहरणं दीयते, सह दिवः निशाहिं दीहरासास दंडा इत्यादि प्राकृतं पद्यं वर्तते। अर्थः अस्ति कि या विरहिणी वर्तते, कर्पूरमंजरी या विरहिणी अस्ति, तस्याः उच्यते तस्याः विषये कि दिवस निशाभिः सह तस्याः श्वासदंडाः दंडाकाराः दीर्घाः ये श्वासदंडाः ये सन्ति दंडाकाराः श्वासाः
ते दीर्घाः सन्ति। तस्याः विरहिण्याः कृते दिवसाः अपि दीर्घाः भवन्ति, निशाः अपि रात्रयः अपि दीर्घाः भवन्ति। तत् उच्यते दिवसनिशाभिः सह श्वासदण्डाः दीर्घाः सन्ति। दण्डाकाराः श्वासाः दीर्घाः सन्ति। अत्र श्वास विरहत् दशायां श्वासस्य दीर्घत्वं प्रसिद्धम् एव वर्तते। एवं विरह समये दुःखस्य यः समयः भवति स झटिति न गच्छति, अतः सोऽपि दीर्घः भवति। एवं तस्याः विरहिण्याः वाष्पधाराः गलन्ति। अश्रूणां धाराः नेत्राभ्यां निपतन्ति। कथं मणिबलयैः सह सा नायिका मणिजटितानि बलयानि कंकणान् धारयति, तमणिबलयानि अपि पतन्ति, अश्रुधाराः अपि पतन्ति। सा एतावती दुर्बला जाता, तन्वी जाता, कृशांगी जाता, कृशा जाता, यदवशात् तस्याः हस्तयोः यानि मणिजटितानि बलयानि सन्ति तानि पतन्ति, तो वाष्पधारा भी सह पतन्ति। तव सुभग वियोगे, हे सुभग, हे सुंदर नायक, तव वियोगे तस्याः उद्विग्नायाः विरहिण्याः नायिकायाः तनुलतया सह, लता सदृश्या तन्वा सह, शरीरेण सह जीविताशापि दुर्बला जाता। अत्र दिवसनिशाभिः सह दीर्घाः श्वासदण्डाः सन्ति। अत्र दीर्घाः इति यत् विशेषणं वर्तते, तो दीर्घाः इति पदं दीर्घत्वं श्वासदण्डेषु बोधयति, यभिधया बोधयति। यतो हि श्वासदण्डाः इति प्रथमान्तं, तद् विशेषणं प्रथमान्तं दीर्घाः इति वर्तते। तर्हि दीर्घाः भिन्नाः श्वासदण्डाः सन्ति। अत्र दीर्घत्वं दीर्घाः इति पदेन बोध्यते। दीर्घाः इति शब्देन अर्थात् शब्दव्यापारेण अभिधया बोध्यते। तो श्वासदण्डे यत् दीर्घत्वं वर्तते, दीर्घत्वस्य यः अन्वयः वर्तते स शाब्दः अस्ति। एवं दिवसनिशासु, तो दिवसनिशाः अपि दीर्घाः भवन्ति। अत्र दिवसनिशासु यत् दीर्घत्वं वर्तते, तो दीर्घा इति पदं सहार्थबलात् दीर्घत्वं दिवसनिशासु बोधयति। तो दीर्घत्वस्य दिवसनिशासु यः वर्तते अन्वयः, दीर्घत्वं यत् दिवसनिशासु वर्तते तत् वर्तते आर्थं, सहार्थबलात् आगतम्, अर्थात् आगतम्, अतः आर्थं दीर्घत्वं वर्तते। एवं वाष्पधाराः गलन्ति, पतन्ति। तो अत्र वाष्पधारासु गलनकर्तृत्वं, पतनकर्तृत्वं गलन्ति इति पदेनैव बोध्यते। गलन्ति इति पदं गलनरूप पतनरूपः यः अर्थः तस्य अन्वयं शब्दतः बोधयति। शाब्दः वर्तते, अभिधा प्रयोज्यः अत्र अन्वयबोधः वर्तते, तभिधा प्रयोज्यत्वम् अन्वये अस्ति, अतः शाब्दत्वं वर्तते।
किंतु मणिबलयेषु गलनस्य अन्वयः गलन्ति इति पदेन अर्थतः बोध्यते सहार्थबलात्। तथैव जीविताशा या वर्तते तो जीविताशा दुर्बला, अत्र दुर्बलत्वं शब्दतः प्रतीयते जीविताशायाम्, किंतु दुर्बलत्वं दिवसनिशासु अत्र तनुलतायां लता सदृश्यां तन्वां तस्याः विरहिण्याः कर्पूरमञ्जर्याः तन्वां शरीरे अर्थतः प्रतीयते। अतएव उक्तं श्वासदण्डादिगतं दीर्घत्वादि यत्र शाब्दं वर्तते, किंतु दिवसनिशादिगतं यत् दीर्घत्वादि वर्तते तत् सहार्थ सामर्थ्यात् प्रतीयते। सहार्थः यः शब्दः सः शब्दः उक्तः, क्वचन सहार्थ शब्दस्य अप्रयोगेऽपि भवति। वृद्धो यूना तल्लक्षणश्चेत् विशेषः इत्यादि सूत्र वृद्धो यूना इति निर्देशेन सहार्थस्य अप्रयोगेऽपि सहोक्ति भवति। अत्र सहोक्तेः अलंकारत्वं वर्तते। अत्र अतिशयोक्तिः या वर्तते सा चमत्कार मूलिका वर्तते। अत्र एवं वर्तते श्वासदण्डाः पूर्वं दीर्घा भवन्ति, तदनन्तरं विरहेण श्वासदण्डाः दीर्घा भवन्ति, तदनन्तरं दिवसाः निशाश्च दीर्घाः अनुभूयन्ते, विरहिण्या दीर्घाः अनुभूयन्ते। एवं दिवस निशासु दीर्घत्वं पश्चात् आगच्छति, पूर्वं तु विरहवशात् श्वासदण्डेषु दीर्घत्वं पूर्वम् आगच्छति। एवं अत्र दीर्घत्वस्य श्वासदण्डे पूर्वता वर्तते, दिवस निशासु तत्र पश्चात् आगच्छति, अतः अपरत्वं वर्तते। किंतु यत्र पौर्वापर्यः यः वर्तते क्रमः दीर्घत्व भवनस्य, स क्रमः यत्र विपरीतः कृतः सः एव उक्तः। योगपद्येन अत्र दीर्घत्वं श्वासदण्डेऽपि उक्तं, दिवसनिशासु अपि उक्तं। श्वासदण्डेषु दीर्घत्वं विना दिवसनिशासु दीर्घत्वं न संभवति। एवमेव वाष्पधारा या वर्तते तो अश्रूणि पूर्वं पतन्ति, तदनन्तरं शरीरं दुर्बलं भवति, तदनन्तरं च हस्ते दुर्बले सति हस्तात् मणिबलयानि पतन्ति। तर्हि मणिबलय पतनं कार्यं वर्तते, एवं च वाष्पधारा पतनं वर्तते कारणं। किंतु कार्यकारणयोः अत्र पौर्वापर्यं यत् वर्तते तत् अत्र तस्य विपर्ययः कृतः, वैपरीत्यं कृतं। योगपद्येन कार्यकारणयोः उक्तिः अस्ति। एवमेव तनुलता शरीरलता लता सदृशी तनुः पूर्वं दुर्बला भवति, तत् दुर्बलायां तन्वां सत्यां तत्र जीविताशा जाबवर्ति, जीवनस्य आशा सा दुर्बला भवति। एवं तनुलतायां दुर्बलत्वं जीविताशायाः दुर्बलत्वस्य कारणं वर्तते। जीविताशायां यत् वर्तते दुर्बलत्वं तत् कार्यभूतं वर्तते, किंतु कार्यकारणयोः अत्र पौर्वापर्य रूपः यः क्रमः स योगपद्येन यत्र विवक्षितः उक्तः। अतः अत्र अतिशयोक्तिः कार्यकारणयोः पौर्वापर्य विपर्ययः यः वर्तते
तद्रूपातिशयोक्तिः अत्र सहोक्तौ मूलरूपेण तिष्ठति। अतः अत्र अति सहोक्तिः यः वर्तते, या सहोक्तिः अस्ति सा अलङ्कारः अस्ति। किन्तु पुत्रेण सह पिता गच्छति, अत्र तादृशः कार्यकारणभावः विवक्षितः नास्ति यत् पूर्वं पिता एव पादप्रक्षेपं करोति तदनन्तरं पुत्रः एव करोति इति तादृशी तत्र विवक्षा नास्ति। अतः तत्र अलङ्कारत्वं न भवति। एवं सहार्थबलात् पदस्य उभयान्वयिनः अर्थस्य बोधकत्वं यत् वर्तते तत् अस्ति सहोक्तिः। सहोक्तेः इदमेव लक्षणं परिष्कृत्य रसगंगाधर कृता प्रतिपादितं वर्तते। गुणप्रधान भावावच्छिन्न सहार्थ रूपः यः सम्बन्धः साहित्यं सा एव सहोक्तिः अस्ति। अस्तु एतावदेव उक्त्वा विरम्यते।